भारत स्वातन्त्र्यामृत सुस्मृतिदायकमेव विभातमिदं दायकमेव विभातमिदं। सर्वेभ्यः स्वतन्त्रता दिवसस्य शुभकामनाः। स्वतन्त्रता सर्वेभ्यः प्राणिभ्यः प्रिया भवति। जीवजन्तवः अपि पराधीनतायां कष्टम् अनुभवन्ति। 47-उत्तर-900-सहस्रतमवर्षस्य आगस्ट् मासस्य 15 दिनाङ्के भारतराष्ट्रं स्वतन्त्रम् अभवत्। अतः अयं दिवसः स्वतन्त्रता दिवसः इति कथ्यते। अस्मिन् दिवसे राष्ट्रपतिः राष्ट्रम् अभिसम्बोधयति। देशभक्ताः सर्वे भारतीयाः इमं राष्ट्रीयपर्वरूपेण स्मरन्ति। यद्यपि अस्माकं राष्ट्रे अनेकानि पर्वाणि सन्ति, तथापि इदमेकम् अत्यन्तं महत्त्वपूर्णं राष्ट्रीयपर्व भवति। अयं दिवसः इतिहासे सुवर्णाक्षरैः अङ्कितः अस्ति। अमुं दिवसं सर्वे जनाः महता उत्साहेन सम्मानयन्ति। बालाः, वृद्धाः, युवानश्च सर्वे प्रसन्नाः दृश्यन्ते। सर्वत्र भारतमातुः जयघोषः श्रूयते। इतः परमपि मम राष्ट्रं परमोन्नतस्थानेषु स्वतन्त्रतया विराजमानं भवतु इति कामये। जयतु भारतम्। जयतु भारतम्।